नमस्ते सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी व्याघ्रसंरक्षणार्थं स्वजीवितं समर्पितवान् प्रसिद्धपरिस्थितिप्रवर्तकः वाल्मीकि थापर् महाशयः दिल्लीराज्ये कौडिल्यमार्गवसत्यां दिवं गतः। महाशयस्य अस्य भार्या सिनेमा नाटकमेखलायां सजीवा श्रीमती संजना कपूर अस्ति। 50 वर्षादारभ्य महाशयोऽयं वन्यजन्तूनां संरक्षणे व्यापृतः आसीत्। लैंड ऑफ टाइगर प्रभृतीनां 32 ग्रन्थानां रचयिता च भवति श्री वाल्मीकि थापर्। अस्मिन् वर्षे मे मासे यात्रिकानां संख्यायां बृहती वर्धना कण्णूर् विमानपत्तनस्थाने सूचिता। यात्रिकाणां संख्या अतीतवर्षात् 39% उपरि आगच्छति। विमानसेवनासंख्यायां 36% वर्धनं च सूचितम्। धन्यवादः।